श्रुतिविप्रति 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 पन्नाते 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 यदा स्थास्यति यदा स्थास्यति यदा स्थास्यति निश्चला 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 समाधावचला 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 बुद्धिः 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 तदा योग तदा योग तदा योग नवाप्स्यसि मवाप्स्यसि मवाप्स्यसि श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योग योगमवाप्स्यसि When you are not confused by what you have heard and your wisdom stands steady and unmoving in the self, you shall attain yoga, self-realization. अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच स्थितप्रज्ञस्य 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 का भाषा का भाषा का भाषा समाधिस्थस्य समाधिस्तस्य समाधिस्तस्य केशव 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 स्थितधी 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 किं प्रभाषेत किं प्रभाषेत किं प्रभाषेत किमासीत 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 व्रजेत किम् व्रजेत किं व्रजेत किम् अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधी किं प्रभाषेत किमस्तीत व्रजेत किम् O Keshava, what is the description of one who stays in the space of completion in present moment and is merged in the restful awareness of truth and wisdom? How does one of steady wisdom speak? How does he sit? How does he walk? श्रीभगवानुवाच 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 प्रजहाति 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 यदा कामान् यदा कामान् सर्वान् पार्थ सर्वान् पार्थ सर्वान् पार्थ मनोगतान् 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 आत्मन्येव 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 मनातुष्टः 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 स्थितप्रज्ञस्त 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 दोच्यते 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 श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः सदोच्यते Sri Bhagavan says, O
completely all the desires of the mind and is satisfied in the self. By the self, he is said to be Stita Prajna, one of steady wisdom in completion. दुःखेष्वनु Dukkeshvano, Dukkeshvano, विघ्नमनः Vignamanaha, Vignamanaha, सुखेषु Sukeshu, Sukeshu, विगतस्पृहः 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 वीतराग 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 भयक्रोधः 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 स्थितधीर् Stitadhir, Stitadhir, मुनिरुच्यते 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 दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते he whose mind is not disturbed by adversity and whose is prosperity does not go after other pleasures. He who is free from attachment, fear or anger is called a sage of steady wisdom. यः सर्वत्र यः सर्वत्र नभिस्नेह लभिस्नेह लभिस्नेह तत्तत्प्राप्य तत्तत्प्राप्य शुभाशुभम् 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 नाभिनन्दन्ति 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 न द्वेष्टि न द्वेष्टि न द्वेष्टि तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता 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 यः सर्वत्रानभिस्नेह तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता His wisdom is fixed to is everywhere without attachment, meeting with any good or bad, and who neither rejoices nor hates. यदा संहरते यदा संहरते यदा संहरते चायम् चायं चायं कूर्मोऽङ्गानीव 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 सर्वशः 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 इन्द्रियाणि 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 इन्द्रियार्थेभ्य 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 तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता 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 यदा संहरते चायम् कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता As the tortoise withdraws its limb from all sides when a person withdraws his senses from the sense object,
His wisdom becomes steady in completion. विषया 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 विनिवर्तन्ते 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 निराहारस्य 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 देहिनः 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 रसवर्जम् रसवर्जं रसवर्जं रसोऽप्यस्य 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 परं दृष्ट्वा परं दृष्ट्वा निवर्तते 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 विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते From the body the sense objects turn away, but the desires remain. His desire also leaves him on seeing the Supreme. यततो Yatato yatato ह्यापि कौन्तेय yapi kaunteya yapi kaunteya पुरुषस्य purushasya purushasya विपश्चितः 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 इन्द्रियाणि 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 प्रमाथीनि प्रमादीनि प्रमादीनि हरन्ति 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 प्रसभं मनः प्रसभं मनः प्रसभं मनः यततो ह्यापि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः O Kaunteya, the turbulent senses carry away the mind of a wise man, though he is striving to be in control. तानि सर्वाणि तानि सर्वाणि तानि सर्वाणि संयम्य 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 युक्त आसीत युक्त आसीत युक्त आसीत मत्परः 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 वशे हि वशे हि वशे हि यस्येन्द्रियाणि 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 तस्य प्रज्ञा तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता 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 तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता having restrained them and all he sits steadfast intent on me his mind is steady in the present whose senses are under control ध्यायतो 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 विषयान् पुंसः विषयान् पुंसः विषयान् पुंसः सङ्गस्तेषु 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 पजायते अजायते अजायते सङ्गात् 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 सञ्जायते कामः सञ्जायते कामः
सञ्जायते कामः कामात् क्रोधो कामात् क्रोधो विजायते विजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते When a man thinks about objects, it gives rise to attachment for them. From attachment, desire arises. From desire, anger is born. क्रोधात् भवति क्रोधात् भवति सम्मोहः सम्मोहः सम्मोहात् सम्मोहात् स्मृतिविभ्रमः स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशात् प्रणश्यति From anger arises delusion. From delusion, loss of memory. From loss of memory, the destruction of discrimination. From destruction of discrimination, he perishes. रागद्वेष वियुक्तैस्तु विषयानि इन्द्रियैश्वरन् आत्मवश्यैर् विधेयात्मा विधेयात्मा प्रसादम् अधिगच्छति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति. The self-controlled man moving among objects with his senses under control, free from both attraction and repulsion, attains peace. प्रसादे सर्वदुःखानां हानिरस्यो पजायते प्रसन्न चेतसो ह्याशु बुद्धि पर्यवतिष्ठते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते.
All pains are destroyed in that peace. From the intellect of the tranquil mind that soon becomes steady. नास्ति बुद्धि नास्ति बुद्धि नास्ति बुद्धि प्रयुक्तस्य रयुक्तस्य रयुक्तस्य न चायुक्तस्य न चायुक्तस्य न चायुक्तस्य भावना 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 न चाभावयत न न च च भावयत न च भावयत शान्तिः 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 अशान्तस्य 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 कुतः सुखम् कुतः सुखम् कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावयत शान्ते अशान्तस्य कुतः सुखम् A person not in self-awareness cannot be wise or happy or peaceful. How can there be happiness to one without peace? इन्द्रियाणाम् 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 हि चरताम् हि चरताम् हि चरताम् यन्मनो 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 नुविधीयते नु विधीयते नु विधीयते तदस्य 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 हरति प्रज्ञाम् हरति प्रज्ञाम् हरति प्रज्ञाम् वायुर्ना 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 वमिमाम्भसि स्वमिमाम्बसि वमिमाम्बसि इन्द्रियाणाम् इन्द्रियाणाम् हि चरताम् यन्मनो नु विधीयते तदस्य हरति प्रज्ञाम् वायुर्नावमिमाम्भसि He loses his awareness of the present moment when his mind flows the wandering senses, just as the wind carries away a boat in the waters. तस्माद्यस्य तस्माद्यस्य महाबाहो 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 निगृहीतानि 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 सर्वशः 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 इन्द्रियाणि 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 इन्द्रियार्थेभ्यः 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 तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता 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 तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता O Mahabaho, his knowledge is therefore steady, whose senses are completely detached from sense objects. या निशा यानिशा यानिशा सर्वभूतानां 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 तस्यां जागरति तस्यां जागर्ति
तस्यां जागर्ति संयमी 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 यस्यां जाग्रति यस्यां जागृति यस्यां जागृति भूतानि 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 सा निशा सा निशा सा निशा पश्यतो मुनेः पश्यतो मुनेः पश्यतो मुनेः या निशा सर्वभूतानां तस्यां जागर्ति संयमी तस्यां जागृति भूतानि सा निशा पश्यतो मुनेः The self-control man lies awake in that which is night to all beings, that in which all beings are awake is the night for the sage who sees. आपूर्यमानम् आपूर्यमाणम् आपूर्यमाणम् अचलप्रतिष्ठम् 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 समुद्रमाप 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 प्रविशन्ति यद्वत् प्रविशन्ति यद्वत् प्रविशन्ति यद्वत् तद्वत्कामायम् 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 प्रविशन्ति सर्वे प्रविशन्ति सर्वे प्रविशन्ति सर्वे स शान्तिमाप्नोति स शान्तिमाप्नोति स शान्तिमाप्नोति न कामकामी न कामकामी न कामकामी आपूर्यमानम् अचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायम् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी Just as all waters enter the ocean, he attains peace into whom all desires enter, which when filled from all sides remains, unmoved nor the desire of desires. विहाय कामान्य विहाय कामान्य विहाय कामान्य सर्वान् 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 पुमांश्चरति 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 निःस्पृहः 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 निर्ममो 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 निरहङ्कारः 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 सशान्तम् सशान्तिम् सशान्तिम् अधिगच्छति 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 विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति The man who moves about abandoning all desires without longing, without the sense of I and mine, attains peace. एषा ब्राह्मी एषा ब्राह्मी एषा ब्राह्मी स्थितिः पार्थ स्थितिः पार्थ स्थितिः पार्थ नैनां प्राप्य नैनां प्राप्य नैनां प्राप्य विमुह्यति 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 स्थित्वा स्याम् स्थित्वा स्याम् स्थित्वा स्याम् अन्तकालेऽपि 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 ब्रह्मनिर्वाण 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 पृच्छति
पृच्छति एषा ब्राह्मी स्थितः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति O Partha, this is the state of Brahman, Brahmastiti. None is deluded after attaining this, even at the end of life. Once attained Brahma Nirvana, oneness with Brahman when established in this state. इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। In the Upanishad of Srimad Bhagavad Gita, the scripture of yoga dealing with Brahma Vidya, Yoga Shastra, the science of Brahman, the supreme absolute in the form of Sri Krishna Arjuna Samvada, dialogue between Sri Krishna and Arjuna. This is the second chapter named Sankhya Yoga, the yoga of knowledge of completion.